दिशः परिस्वः स्वः परिदिशो दिशः परिस्वः परिस्वः स्वः परिपरिस्वः स्वरिति स्वः ऋतस्य तन्तुं तन्तुमृतस्य ऋतस्य तन्तुं विततं विततं तन्तुमृतस्य ऋतस्य तन्तुं विततम् तन्तुं विततं विततं तन्तुं तन्तुं विततं विसृज्य विसृज्य विततं तन्तुं तन्तुं विततं विसृज्य विततं विसृज्य विसृज्य विततं विततं विसृज्य तत्तद्विसृज्य विततं विततं विसृज्य तत् विततमिति विततम् विसृज्य तत्तद्विसृज्य विसृज्य तदपश्यदपश्यत् तद्विसृज्य विसृज्य तदपश्यत् विसृज्येति विसृज्य तदपश्यदपश्यत् तत्तदपश्यत् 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 तत् अपश्यत् तत्तदपश्यदपश्यत् तदभवदभवत् तदपश्यदपश्यत् तदभवत् तदभवदभवत् तत्तदभवत् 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 तत् अभवत् तत्तदभवदभवत् तदा आसीदासीत् तदभवदभवत् तदा आसीत् तदा आसीदासीत् तत्तदा आसीत् आसीदित्यासीत् सदसस्पतिम् पदिग्रह सदसस्पतिमद्भुतमद्भुतम् पदिग्रह सदसस्पतिमद्भुतम् पतिमद्भुतमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् प्रियमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् अद्भुतम् प्रियम् प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्येन्द्रस्य प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्य प्रियमिन्द्रस्येन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् काम्यमिन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् इन्द्रस्य काम्यम् काम्यमिन्द्रस्येन्द्रस्य काम्यम् काम्यमिति काम्यम् सनिम् मेधाम् मेधाग्र सनिग्र सनिम् मेधामयाशिषमयाशिषम् मेधाग्र सनिग्र सनिम् मेधामयाशिषम् मेधामयाशिषमयाशिषम् मेधाम् मेधामयाशिषग्रस्वाहा स्वाहायाशिषम् मेधाम् मेधामयाशिषग्रस्वाहा अयाशिषग्रस्वाहा स्वाहायाशिषमयाशिषग्रस्वाहा स्वाहेति स्वाहा निकामे निकामे नो नो निकामे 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 निकामेन पर्जन्यः पर्जन्यो नो निकामे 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 निकामेन पर्जन्यः निकामे निकाम इति निकामे निकामे पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो वर्षतु पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः फलवत्यो वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः वर्षतु फलवत्यः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो नो नः फलवत्यः फलवत्यो न ओषधय ओषधयो नः फलवत्यः फलवत्यो न ओषधयः फलवत्य इति फलवत्यः न ओषधय ओषधयो नो न ओषधयः पच्यन्ताम् पच्यन्तामोषधयो नो न ओषधयः पच्यन्ताम् ओषधयः पच्यन्ताम् पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो योगक्षेमो नः कल्पताम् योगक्षेम इति योगक्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम् इहारेव गौतमः हरद्वाज वयमेव गौतमोऽयम् हरद्वाज
इमामेव विश्वामित्रजमदग्नि अयमेव विश्वामित्रोऽयं जमदग्निरिमावेव वसिष्ठकश्यपावयमेव वसिष्ठोऽयं कश्यपो भागे भातृर्वाचा खण्डमद्यतेऽर्हवै नामैकत्यदत्रेति सर्वस्यात्ता भवति सर्वमस्यान्नं भवति य एवं वेद पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ॐ ब्रह्मैवाहमस्मि हरिः ॐ Our speaker this evening is His Holiness Sri Vivekananda Saraswati Swamiji, the Kuladhipati and head of the Gurukul Prabha